44 सर्गः। किङ्करनिषूदनम्। ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवुस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः निद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसाम् च निमित्तानि क्रूराणि प्रतिपेदिरे। ततो गतायाम् निद्रायाम् राक्षस्यो विकृताननाः तद्वनम् तदृशुर्भग्नम् तम् च वीरम् महाकपिम्। स ता दृष्ट्वा महाबाहुः महासत्त्वो महाबलः चकार सुमहद्रूपम् राक्षसीनाम् भयावहम्। ततस्तम् गिरिसङ्काशम् अतिकायम् महाबलम् राक्षस्यो वानरम् दृष्ट्वा पप्रच्छुर्जनकात्मजाम्। कोऽयम् कस्य कुतो वायम् किन्निमित्तमिहागतः कथम् त्वया सहानेन संवादकृत इत्युत। आचक्ष्व नो विशालाक्षि मा भूत्ते सुभगे भयम् संवादमसितापाङ्गे त्वया किम् कृतवानयम्। अथाब्रवीत्तदा साध्वी सीता सर्वाङ्गसुन्दरी रक्षसाम् भीमरूपाणाम् विज्ञाने मम का गतिः। यूयमेवाभिजानीता योऽयम् यद्वा करिष्यति अहिरेव ह्यहेः पादान् विजानाति न संशयः। अहमप्यस्य भीतास्मि नैनम् जानामि कोऽन्वयम् वेद्मि राक्षसमेवैनम् कामरूपिणमागतम्। वैदेह्यावचनम् श्रुत्वा राक्षस्यो विद्रुता दिशः स्थिता काश्चिद्गता काश्चित् रावणाय निवेदितुम्। रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपम् वानरम् भीमम् आख्यातुमुपचक्रमुः। अशोकवनिका मध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादः तिष्ठत्यमितविक्रमः। न च तम् जानकी सीता हरिम् हरिणलोचना अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति। वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया। तेन तद्भुतरूपेण यत्तत्तव मनोहरम् नानामृगगणाकीर्णम् प्रमृष्टम् प्रमदावनम्। न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी सीता स तेन न विनाशितः। जानकी रक्षणार्थम् वा श्रमाद्वा नोपलक्ष्यते अथवा कश्रमस्तस्य सैव तेनाभिरक्षिता। चारुपल्लवपुष्पाढ्यम् यम् सीता स्वयमास्थिता प्रवृद्धः शिंशपावृक्षः स च तेनाभिरक्षितः। तस्योग्ररूपस्योग्रम् त्वम् दण्डमाज्ञातुमर्हसि। सीता सम्भाषिता येन तद्वनम् च विनाशितम्। मनः परिगृहीताम् ताम् तव रक्षो गणेश्वरा कः सीतामभिभाषेत यो न स्यात्त्यक्तजीवितः। राक्षसीनाम् वचः श्रुत्वा रावणो राक्षसेश्वरः हुताग्निरिव जज्वाल कोपसंवर्तितेक्षणः। तस्य क्रुद्धस्य नेत्राभ्याम् प्रापतन्नस्रविन्दवः दीप्ताभ्यामिव दीपाभ्याम् सार्चिषस्नेहबिन्दवः। आत्मनः सदृशान् शूरान् किङ्करान्नाम राक्षसान् व्यादिदेशमहातेजा निग्रहार्थम् हनूमतः। तेषामशीतिसाहस्रम् किङ्कराणाम् तरस्विनाम् निर्युर्भवनात्तस्मात् कूटमुद्गरपाणयः। महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद्ग्रहणोन्मुखाः। ते कपिं तं समासाद्य तोरणस्थम् अवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकम् ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः आजघ्नुर्वानरश्रेष्ठम् शरैश्चादित्यसन्निभैः मुद्गरैः पट्टसैः शूलैः प्रासतोमरशक्तिभिः परिवार्य हनूमन्तम् सहसा तस्थुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षितावा विद्यलाङ्गूलम् ननाद च महास्वनम् स भूत्वा सुमहाकायो हनुमान् मारुतात्मजः दृष्टमास्फोटयामास लङ्काम् शब्देन पूरयन् तस्यास्फोटितशब्देन महता चानुनादिना पेतुर्विहङ्गा गगनात् उच्चैश्चेदमघोषयत् जयत्यतिबलो रामो लक्ष्मणस्य महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहम् कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानाम् निहन्ता मारुतात्मजः न रावणसहस्रम् मे युद्धे प्रतिबलम् भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीम् लङ्काम् अभिवाद्य च मैथिलीम् समृद्धार्थो गमिष्यामि मिषताम् सर्वरक्षसाम् तस्य सन्नादशब्देन ते भवन् भयशङ्किताः ददृशुश्च हनूमन्तम् सन्ध्यामेघमिवोन्नतम् स्वामि सन्देश निःशङ्काः ततस्ते राक्षसाः कपिम् चित्रैः प्रहरणैर्भीमैः अभिपेतुः सहस्रशः स तैः परिवृतः शूरैः सर्वतः स महाबलः आससादायसं भीमम् परिघम् तोरणाश्रितम् सतं परिघमादाय जघान च निशाचरान् सपन्नगमिवादाय स्फुरन्तम् विनतासुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः स हत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धकाङ्क्षी पुनर्वीरः तोरणम् समुपाश्रितः ततस्तस्माद्भयान्मुक्ताः कतिचित्तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् स राक्षसानाम् निहतन्महद्बलम् निशम्य राजा परिवृत्तलोचनः समादिदेशाप्रतिमम् पराक्रमे प्रहस्तपुत्रम् समरे सुदुर्जयम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे किङ्करनिषूदनम् नाम 42 सर्गः।